अथ सप्तत्रिंशः सर्गः कुमारोत्पत्तिः। तप्यमाने तपो देवे सेन्द्रासाग्नि पुरोगमाः सेनापतिमभीप्सन्तः पितामहमुपागमन् ततो ब्रुवन् सुराः सर्वे भगवन्तं पितामहं प्रणिपत्य सुराः सर्वे सेन्द्रासाग्नि पुरोगमाः यो नः सेनापतिर्देवा दत्तो भगवता पुरा स न जातोऽद्य भगवन्मस्मदैरिव निबर्हणः तत्पिता भगवान् स शर्वो हिमवच्छिखरेद्य वै तपः परममास्थाया तप्यते स्म सहोमया यदत्रानन्तरं कार्यं लोकानां हितकाम्यया संविधत्स्वाविधानज्ञत्वं हीनः परमागतिः। देवतानां वचः श्रुत्वा सर्वलोकपितामहः सान्त्वयन्मधुरैर्वाक्यैः सिदशानिदमब्रवीत् शैलपुत्र्या यदुक्तं तन्न प्रजाः स्वासु सपत्निषु तस्या वचनमक्लिष्टं सत्यमेव न संशयः। यमाकाशगा गङ्गा यस्यां पुत्रं हुताशनः जनयिष्यति देवानां सेनापतिमरिन्दमं ज्येष्ठा शैलेन्द्रदुहिता मानयिष्यति तं सुतं उमायास्तद्बहुमतं भविष्यति न संशयः। तच्छ्रुत्वा वचनं तस्या कृतार्था रघुनन्दनन प्रणिपत्यासुरा सर्वे पितामहमपूजयन् ते गत्वा पर्वतं रामा कैलासं धातुमण्डितम् अग्निं नियोजयामासुः पुत्रार्थं सर्वदेवताः देवकार्यमिदं देवा संविधत्स्वमहुताशना शैलपुत्र्यां महातेजो गङ्गायां तेजौत्सृज देवतानां प्रतिज्ञाया गङ्गामभ्येत्य पावकः गर्भं धारय वै देवी देवतानामिदं प्रियम् अग्नेस्तु वचनं श्रुत्वा दिव्यं रूपमधारयत् दृष्ट्वा तन्महिमानं स समन्तादवकीर्यत समन्तस्तदा देवीमभ्यषिञ्चत पावकः सर्वस्रोतांसि पूर्णानि गङ्गाया रघुनन्दन तमुवाच ततो गङ्गा सर्वदेव पुरोगमम् अशक्ता धारणे देवा तेजस्तव समुद्धतं दह्यमानाग्निना तेन सम्प्रव्यथितचेतन अथा ब्रवीदिदं गङ्गां सर्वदेव पुरोहितः इह हैमवते पादे गर्भोऽयं सन्निवेश्यतां श्रुत्वा त्वग्निवचो गङ्गा तं गर्भामतिभास्वरम् उत्ससर्ज महातेजाः स्रोतोभ्याहि तदा नघ यदस्या निर्गतं तस्मात् तप्तजाम्बूनदप्रभं काञ्चनं धरणीं प्राप्तं हिरण्यमतुलप्रभं ताम्रं कृष्णायसं चैव तैक्ष्ण्यादेवाभ्यजायत बलं तस्याभवत् तत्रात्रपोऽसीसकमेव च तदेतद्धरणीं प्राप्य नानाधातुरवर्धत निक्षिप्तमात्रे गर्भे तु तेजोभिरभिरञ्जितं सर्वं पर्वतसन्नद्धं सौवर्णामभवद्वनं तृणवृक्षालता गुल्मं सर्वं भवति काञ्चनं तं कुमारं ततो जातं सेन्द्रासह मरुद्गणाः क्षीरसम्भवनार्थाय कृत्तिका समयोजयन् तः क्षीरं जातमात्रस्य कृत्वा समयमुत्तमम् ददुः पुत्रोऽयमस्माकं सर्वासामिति निश्चिताः ततस्तु देवताः सर्वाः कार्तिकेय इति ब्रुवन् पुत्रस्त्रैलोक्यविख्यातो भविष्यति न संशयः तेषां तद्वचनं श्रुत्वा स्कन्नं गर्भपरिस्रवे स्नापयन् परया लक्ष्म्या दीप्यमानं यथानलं स्कन्द इत्युब्रवन् देवाः स्कन्नं गर्भपरिस्रवात् कार्तिकेयं महाभागं काकुस्त्वा ज्वलनोपमम् षण्णां षडाननो भूत्वा जग्राहास्तनजम्पयः गृहीत्वा क्षीरमेकाह्ना सुकुमारावपुस्तदा षण्णां षडाननो भूत्वा जग्राहास्तनजम्पया गृहीत्वा क्षीरमेकाह्ना सुकुमारावपुस्तदा अजयत् स्वेन वीर्येण दैत्यसैन्यगणान् विभुः सुरासेना गणपतिं ततस्तमलोद्यतम् अभ्यषिञ्चिन् सुरगणाः समेत्याग्निपुरोगमाः एष ते रामगङ्गाया विस्तरोभिहितो मया कुमारा सम्भवश्चैव धन्यः पुण्यस्तथैव च भक्तश्च यः कार्तिकेये काकुस्ता भुवि मानवः
आयुष्मान् पुत्रपौत्रैश्च स्कन्दसालोक्यतां प्रजेत्। ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे कुमारोत्पत्तिः नाम 37 सर्गः। 38 सर्गः सगरपुत्रजन्म। तां कथां कौशिको रामे निवेद्य मधुराक्षरं पुनरेवापरं वाक्यं काकुत्स्थामिदमब्रवीत्। अयोध्याधिपतिः शूरः पूर्वमासीन्नराधिपः सगरो नाम धर्मात्मा प्रजाकामः सपरञ्च प्रजाः। वैदर्भादुहिता रामा केशिनी नाम नामतः। ज्येष्ठा सगरपत्नी सा धर्मिष्ठा सत्यवादिनी। अरिष्टनेमि दुहिता रूपेणा प्रतिमा भुवि। द्वितीया सगरस्यासीत् पत्नी सुमति संगीता। ताभ्यां सह तदा राजा पत्नीभ्यां तप्तवांस्तपः। हिमवन्तं समासाद्य भृगुप्रस्रवणे गिरौ। अर्धवर्षशते पूर्णे तपसा राधितो मुनिः। सगराया वरं प्रादद् भृगुः सत्यवतां वरः। अपत्यालाभः सुमहान् भविष्यति तव नघ। कीर्तिं च प्रतिमां लोके प्राप्स्यसे पुरुषशभ। एका जनयिता ताता पुत्रं वंशकरं तव। षष्टिं पुत्रसहस्राणि ह्यपराजनयिष्यति। भाषमाणं महात्मानं राजपुत्र्यौ प्रसाद्यतम्। ऊचतुः परमप्रीते कृत्याञ्जलिपुटे तदा। एकः कस्यासुतो ब्रह्मन् का बहून् भजनयिष्यति। श्रोतुमिच्छाहयेत सम्यक् सत्यमस्तु वचस्तव। तयोस्तद्वचनं श्रुत्वा भृगुः परमधार्मिकः उवाच परमां वाणीं स्वच्छन्दोऽत्र विधीयताम्। एको वंशकरो वास्तु बहवो वा महाबलाः। कीर्तिमन्तो महोत्साहा का वाकं वरमिच्छति। मुनयस्तु वचनं श्रुत्वा केशिनी रघुनन्दन। पुत्रं वंशकरं राम जग्राह नृपसन्निधौ। षष्टिं पुत्रसहस्राणि सुपर्णा भगनी तदा। महोत्साहान् कीर्तिमतो जग्राह सुमतिः सुतान्। प्रदक्षिणं ऋषिं कृत्वा शिरसाभिप्रणम्य च जगामा स्वपुरं राजा सभार्यो रघुनन्दन। अथ काले गते तस्मिन् ज्येष्ठा पुत्रं यजायत। असमञ्ज इति ख्यातं केशिनी सगरात्मजं। सुमतिस्तु नरव्याघ्रा गर्भतुम्बं व्यजायत। षष्टिः पुत्रसहस्राणि तुम्बभेदान्विसृताः। घृता पूर्णेषु कुम्भेषु धात्र्यास्तान् समवर्धयन्। कालेन महता सर्वे यौवनं प्रतिपेदिरे। अथ दीर्घेण कालेन रूपयौवनशालिनः। षष्टिपुत्रसहस्राणि सगरस्याभवंस्तथा। स च ज्येष्ठो नरश्रेष्ठः सगरस्यात्मसम्भवः। बालान् गृहीत्वा तु जले सरैवा रघुनन्दन। प्रक्षिप्य प्रहसन्नित्यं मज्जतस्ति निरीक्ष्य वै। एवं पापसमाचारः सज्जनप्रतिबाधकः। पौराणामहिते युक्तः पित्रा निर्वासितः पुरात्। तस्य पुत्रोंशुमान् नाम असमञ्जस्य वीर्यवान्। समन्तः सर्वलोकस्य सर्वव्यापी प्रियं वदः। ततः कालेन महता मतिः समभिजायत। सगरस्य नरश्रेष्ठा यजेयामिति निश्चिता। सकृत्वा निश्चयं राजा सोपाध्यायगणस्तदा। यज्ञकर्मणि वेदग्नो यष्टुं समुपचक्रमे। तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे सगरपुत्रजन्म नाम 38 सर्गः। अथ 39 सर्गः पृथिवीविदारणं। विश्वामित्रवचः श्रुत्वा कथान्ते रघुनन्दनः उवाच परमप्रीतो मुनिं दीप्तमिवानलं। श्रोतुमिच्छामि भद्रन्ते विस्तरेण कथामिमां। पूर्वको मे कथं ब्रह्मन् यज्ञं वै समुपाहरत्। तस्य तद्वचनं श्रुत्वा कौतूहलसमन्वितः विश्वामित्रस्तु काकुत्स्थामुवाच प्रहसन्निव। श्रूयतां विस्तरो रामा सगरस्य महात्मनः।
शङ्करश्वशुरो नामा हिमवानचलोत्तमः विन्ध्यपर्वतमासाद्य निरीक्षेते परस्परं तयोर्मध्ये प्रवृत्तो भूद्यग्नः सा पुरुषोत्तम स हि देशो नरव्याघ्रा प्रशस्तो यज्ञकर्मणि तस्याश्वचर्यां काकुस्ता दृढधन्वा महारथः अंशुमानकरोत्ताता सगरस्य मते स्थितः तस्य पर्वणि तं यज्ञं यजमानस्य वासवः राक्षसीं तमसास्तायां तनुमास्थाय यज्ञीयाश्वपमापाहरत् ह्रियमाणे तु काकोस्ता तस्मिन्नश्वे महात्मनः उपाध्यायगणाः सर्वे यजमानामथाब्रुवन् अयं पर्वणि वेगेन यज्ञीयाशोपनीयते हर्तारं जहि काकोस्था हयश्चैवोपनीयतां यज्ञच्छिद्रं भवत्येतत् सर्वेषामशिवाय नः तत्तथा क्रियतां राजन् यथा छिद्रा क्रतुर्भवेत् उपाध्यायन वचः श्रुत्वा तस्मिन् सदसि पार्थिवः षष्टिं पुत्रसहस्राणि वाक्यमेतदुवाचः गतिं पुत्रा न पश्यामि रक्षसां पुरुषशभाः मन्त्रपूतैर्महाभागैः आस्थितो हि महाक्रतुः तद्गच्छत विचिन्वध्वं पुत्रका भद्रमस्तु वः मालिनीं सर्वां पृथिवीमुपगच्छत एकैकं योजनं पुत्रा विस्तारामभिगच्छत यावत् तुरगसन्दर्शं तावत् कथन मेदिनीं तम्बवैहयहर्तारं मार्गमाणाममाग्नया दीक्षितः पौत्रसहितः सोपाध्यायगणो ह्ययम् इहास्तास्यामि भद्रं वो यावत् तुरगदर्शनं ते सर्वे हृष्टमनसो राजपुत्रा महाबलाः जग्मुर्महीतलं रामा पितुर्वचनयन्त्रिताः गत्वा तु पृथिवीं सर्वां दृष्ट्वाश्वं महाबलाः योजनायामविस्तारम् एकैकोधरणीतलं बिभिदुः पुरुषव्याघ्रा वज्रस्पर्शसमैर्नखैः शलैरशनिकल्पैश्च महलैश्चापि सुदारणैः भिद्यमाना वसुमती ननादा रघुनन्दन नागानां वध्यमानामसुराणां च राघव राक्षसानां च दुर्धर्षः सत्त्वानां विनदोऽभवत् योजनानां सहस्राणि षष्टिं तो रघुनन्दन बिभिदुर्धरणीं वीराः रसातलमनुत्तमम् एवं पर्वतसंवादं जम्बूद्वीपं नृपात्मजाः खनन्तो नृपशार्दूला सर्वतः परिचक्रुमुः ततो देवास गन्धर्वाः सासुराः सह पन्नगाः सम्भ्रान्ता मनसः सर्वे पितामहमुपागमन् ते प्रसाद्य महात्मानं विषण्णवदनास्तदा ऊचुः परमसन्त्रस्ताः पितामहमिदं वचः भगवन् पृथिवी सर्वा खन्यते सगरात्मजैः बहवश्च महात्मानो वध्यन्ते जलधारिणः अयं यज्ञाहरोऽस्माकम् अनेनाश्वपनीयते इति ते सर्वभूतानि हिंसन्ति सगरात्मजाः। तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे पृथिवीविदारणं नाम 39 सर्गः। तत्सत्।